ओम हिरण्यवर्णामिति पंचदशरजस्य सूक्तस्य आनन्दगर्धमचिकिलीतेन्द्रिरासुतारिषयः श्रीरग्निश्च देवता सूक्तेरसभिन्नाध्यासस्त्रोधष्टुभा कांसोऽस्मितामिति चतुर्थे बृहति चन्द्रां प्रभासाम् आदित्यवर्णेति पञ्चमी षष्ठयोतिष्ठभो ततो वष्टावनुष्टुभा तां मा वा पञ्चदशी प्रस्तार्पङ्क्तिश्चन्दसगा इति नानाछन्दांसि हिरण्यवर्णामिति बीजम् कांसोऽस्मितामिति शक्तिः तां मा वा जातभेदिति कीलकम् श्रीमहागौरी प्रीद्धरथे अभिषेचने विनियोगः ध्यानम् अरुण कमल संस्था तत्र जा पुञ्जवर्णा कर कमल धृतश्च भीतियुगमाम्बुजाश्च मणिमुकुट विचित्रा लङ्कृता कल्पजालैर् सकल भुवन माता संततं श्री श्रियै नमः श्री गुरुभ्यो नमः हरि ओम्।